सम्प्रति वयं नगरात् किञ्चित् दूरे शान्तिमये वातावरणे स्वामी विवेकानंद योग अनुसंधान संस्थाने बेंगलुरुस्थे स्मः। यत्र हि आबालवृद्धाः सर्वेपि योगे निरताः। अत्र हि योगम् अधिकृत्य वैज्ञानिक अनुसंधानं प्रवर्त्यते। देश देशान्तरेभ्यः असंख्य लोकाः न केवलं योग प्रशिक्षणार्थं अत्र आयान्ति, ते तु स्वास्थ्य लाभार्थमपि उपयान्ति। We bring all dimensions of yoga, Jnana Yoga, Raja Yoga, Bhakti Yoga, Karma Yoga, and the unity in diversity, and use this to transform the people at the most important. संस्थानेस्मिन् भारतीय भैषज पद्धतिः अवलम्ब्य दुरुह व्याधयोपि प्रशाम्यन्ते। संस्कृत, इफ यू नो, देयर इज संस्कृति। संस्कृति कम्स फ्रॉम संस्कृत ओनली। द नित्यं हिताहार विहार सेवी समीक्षेकारी विषयेषु असक्तः दाता समः सत्यपरः क्षमावान् अप्तोपसेवी च भवत्य रोगः। दिस इज द सीक्रेट विच इज टोल्ड इन आयुर्वेद, हाउ टू बी डिसीज फ्री। एकं शास्त्रमधीयानो न विद्यात् शास्त्रनिश्चयं, तस्मात् बहुश्रुतशास्त्रम्। योगकक्षासु योगविद्यायाः प्राचीनग्रन्थानाम् आधारेण अध्यापनं विधीयते। केन्द्रेस्मिन् देशविदेशेभ्यः समायान्तो विद्यार्थिनः योगशास्त्रस्य अनिर्वचनीयां शक्तिम् अनुभवन्ति। My name is Ravina, I'm from Malaysia. It's been very interesting, very enlightening and very educational thus far. Hello, my name is Shu Chang. I come from China. If you want to learn something real of yoga, please come to the Vivekananda Yoga University. अस्य संस्थानस्य वैशिष्ट्यभूता अस्ति अत्याधुनिकी प्रयोगशाला। योगचर्यायाः ध्यानचर्यायाश्च कारणात् शरीरस्य विभिन्नाङ्गेषु आविर्भूयमानः परिणामः तत्र यन्त्रोपकरणैः विश्लिष्यते। This is the molecular biology lab. Here we try to understand the effect of yoga at molecular level. When I say molecular, it will be right from the gene expression, right from the genes to proteins to lipids, whatever molecules inside and outside the cell, we are going to study that. We have a psychology lab, psychophysiology lab, bioenergy lab, cognitive neuroscience lab, and molecular bioscience lab. So at all levels, when we perform yoga techniques, how it influences our body physiology, that's what we are trying to understand here. न केवलं शरीरे मनसि च अपितु कोशिकास्वपि योगद्वारा आविर्भूयमाने प्रभावे सूक्ष्मतया परीक्षिते सति परिज्ञायते यद् योगशास्त्रं खलु अत्युत्कृष्टं विज्ञानम्। इदं च निश्चप्रचमेव निखिल जगते भारतीय मनीषिणाम् अनुपमम् अवदानम्। छायांकनकारेण रघुना सह अहं ज्योतिः, डीडी न्यूज़।